నమస్తే, అందరూ ఎలా ఉన్నారు? మీ ముందుకి ఇంకొక పాటతో వస్తున్నాను. వసుదేవసుతం దేవం కంసచారూరమర్దనం దేవకీ పరమానందం కృష్ణం వందే జగద్గురం శ్రీకృష్ణం వందే జగద్గురం असति पुष्पसङ्कासं हारनूपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरं श्रीकृष्णं वन्दे जगद्गुरम् कुटिलालसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलं धरं कृष्णं वन्दे जगद्गुरं श्रीकृष्णं वन्दे जगद्गुरम् मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बह्निपिञ्चावचूडाङ्गं कृष्णं वन्दे जगद्गुरं श्रीकृष्णं वन्दे जगद्गुरम् उत्पुल्लपद्मपत्राक्षं नीलजीमूतसन्निभं यादवानं शिरोरत्नं कृष्णं वन्दे जगद्गुरं श्रीकृष्णं वन्दे जगद्गुरम् रुक्मिणीकेलिसंयुक्तं पीताम्बरसुशोभितम् आवास्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरं श्रीकृष्णं वन्दे जगद्गुरम् गोपिकानं कुचद्वन्द्वा कुङ्कुमाङ्कितवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरं श्रीकृष्णं वन्दे जगद्गुरम् आवाक्तरं महोरस्कं वनमालविराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरं श्रीकृष्णं वन्दे जगद्गुरम् कृष्णाष्टकमिदं पुण्यं प्रातरुत्थाय यः पठे कोटिजन्मकृतं पापं स्मरणेन विनाश्यति स्मरणेन विनाश्यति స్మరణేన వినాశ్యతి. నా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. నమస్తే.